ॐ श्री गणेशाय नमः। अथ श्री हनुमत् पञ्चरत्नस्तोत्रम्। सं सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रम् तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं क्षिप्रवेगं कमति च जलधिं ज्वालितं रक्षदुर्गम् शैं तत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवि तले त्रोटितं नागपाशम् ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रम् तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम्
ॐ उच्चाटितं वै सकलभुवतलम् योगनिवृन्दरूपम् शं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनाम् देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् संसिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रम् वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रम् तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनीकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तम् हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम्
ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहशितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तान्त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनीकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं तत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवि तले त्रोटितं नागपाशम् ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहशितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तान्त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनीकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बालरूपं नदगिरिचरणं
कम्पितं सूर्यबिम्बम् मम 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 मन्त्रसिद्धिं कपिकुलतिलकम् मर्दनं साकनीनाम् हुं हुंकारबीजं हनति हनुमत्तम् हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं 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 सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रम् वं वं विश्वरूपं हहहशितं गर्जितं मेघछत्रम् तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरं शाकनीकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मम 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम्
त्वं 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 वेद तत्त्वं बहुरिचयजुषं साम्रचार्थस्वरूपम् कं कं कन्दरे त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवि तले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनाम् देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणम् वायुपुत्रं च रौद्रम् वं वं विश्वरूपम् हहहशितं गर्जितं मेघछत्रम् तं तं त्रैलोक्यनाथं तपति दिनकरम् तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरम् शाकनीकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुं हुंकारबीजं हनति हनुमत्तम् हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं शं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेद तत्त्वं बहुरिचयजुषं साम्रचार्थस्वरूपम् कं कं कन्दरे त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवि तले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनाम् देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणम् वायुपुत्रं च रौद्रम् वं वं विश्वरूपम् हहहशितं गर्जितं मेघछत्रम् तं तं त्रैलोक्यनाथं तपति दिनकरम्
तान्त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यम् कमलमनहरम् शाकनीकालरूपम् रं रामदूतम् रणगजदमितम् रावणच्छेददक्षम् बं बालरूपम् नदगिरिचरणम् कम्पितम् सूर्यबिम्बम् मं मन्त्रसिद्धिम् कपिकुलतिलकम् मर्दनम् शाकनीनाम् हुंकारबीजम् हनति हनुमत्तम् हन्यते शत्रुसैन्यम् दं दीर्घरूपम् धरकरशिखरम् पातितम् मेघनादम् उच्चाटितम् वै सकलभुवतलम् योगनिवृन्दरूपम् शं क्षिप्रवेगम् क्रमति च जलधिम् ज्वालितम् रक्षदुर्गम् शेम तत्त्वम् धनुरुहकुलम् मुच्यते बिम्बकारम् कं कालदुष्टम् जलनिधितरणम् राक्षसानाम् विनाशे दक्षम् श्रेष्ठम् कवीनाम् त्रिभुवनचरताम् प्राणिनाम् प्राणरूपाम् भ्रासतत्त्वम् त्रिभुवनरचितम् दैवतम् सर्वभूते देवानाम् च त्रयाणाम् फणिभुवनधरम् व्यापकम् वायुरूपम् त्वम् वेदतत्त्वम् बहुरिचयजुषम् सामचार्थस्वरूपम् कं कन्दने त्वम् ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तम् झटिति भुवि तले त्रोटितम् नागपाशम् ओङ्काररूपम् त्रिभुवनपठितम् वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनाम् देशे विस्फोटकानाम् ज्वर मनशिरः पीडने नाशकत्वम् संसिद्धिनाथम् प्रणमति चरणम् वायुपुत्रम् च रौद्रम् वं विश्वरूपम् हहहर्षितम् गर्जितम् मेघछत्रम् तं त्रैलोक्यनाथम् तपति दिनकरम् तान्त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यम् कमलमनहरम् शाकनीकालरूपम् रं रामदूतम् रणगजदमितम् रावणच्छेददक्षम् बं बालरूपम् नदगिरिचरणम् कम्पितम् सूर्यबिम्बम् मं मन्त्रसिद्धिम् कपिकुलतिलकम् मर्दनम् शाकनीनाम् हुंकारबीजम् हनति हनुमत्तम् हन्यते शत्रुसैन्यम् दं दीर्घरूपम् धरकरशिखरम् पातितम् मेघनादम् उच्चाटितम् वै सकलभुवतलम् योगनिवृन्दरूपम् शं क्षिप्रवेगम् क्रमति च जलधिम् ज्वालितम् रक्षदुर्गम् शेम तत्त्वम् धनुरुहकुलम् मुच्यते बिम्बकारम् कं कालदुष्टम् जलनिधितरणम् राक्षसानाम् विनाशे
दक्षां श्रेष्ठां कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं साम्रचार्थस्वरूपम् कं कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहशितं गर्जितं मेघछत्रं तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरं शाकनीकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् क्षं शं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं साम्रचार्थस्वरूपम् कं कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां
देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणम् वायुपुत्रं च रौद्रम् वं वं विश्वरूपं हहहशितं गर्जितं मेघछत्रम् तं त्रैलोक्यनाथं तपति दिनकरम् तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनीकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गम् शैं क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवि तले त्रोटितं नागपाशम् ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनाम् देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम्